वदतु। वक्रतुण्ड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा सरस्वति नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ओम सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहैः। ओम शांति शांति शांतिः। श्री गुरुभ्यो नमः। हरिः ओम। बहु सम्यक्, धन्यवादः महोदय। इदानीं किं कुर्मः? अधुना भगवद्गीतायाः श्लोकद्वयम् अस्ति। अस्तु, अग्रे एकं सुभाषितमपि अस्ति। प्रथमं तत् पश्यामः, अग्रे अपि कथामपि यावत् शक्यं कर्तुं शक्नुमः। अस्तु वा महोदय? अस्तु महोदय। इदानीं कुत्र अस्ति? क्लेशः मम कृते अस्ति। श्लोकद्वयं सरलश्लोकः एव, पश्यामः। अस्तु, दृश्यते वा? दृश्यते महोदय। प्रायः स्लैड् शो करोमि। प्रथमं श्लोकं वदतु कृपया। अस्तु, एकनिमिषं तत्र अग्रे। अन्ये च भगवः सूरा मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः। बहु सम्यक्। अन्ये पदच्छेदः अन्ये च भगवः शूराः मत् अर्थे। बहु सम्यक्। त्यक्तजीविताः समस्तपदं तत्र मदर्थे अपि नानाशस्त्रप्रहरणाः तत्र समस्तपदं सर्वे युद्धविशारदाः। देन् अन्ये च बहवः शूराः तत्र सन्ति अस्ति। तत्र विसर्गसन्धि लोपः। सम्यक्। मदर्थे मत् प्लस् अर्थे मदर्थे तत्र जस्त्व सन्ति। बहु सम्यक् महोदय। मत् इत्युक्ते किं जानाति वा? अस्मत् शब्दस्य मत् इति आदेशः। अस्मत् शब्दस्य मम कृते इति अर्थः। अस्तु, मत् मम कृते। त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे तत्र सन्धि नास्ति युद्धविशारदाः। सम्यक्। देन् पदश्चेदः सामान्यर्थः कः इति भवती पठति वा? न केवलम् एतवन्तः अन्येपि बहवः मदर्थं प्राणान् समर्पयितुं सिद्धाः बहुविधानि प्रहारसाधनानि शस्त्राणि धृतवन्तः समरनिष्णातः विक्रमिणः सैन्ये सन्ति। केवलम् एतवन्तः because for this I will try to do this. Many people are ready to. पूर्वश्लोके किम् आसीत्? दुर्योधनः किं कृतवान्? बहवः शूराः तेषां नामानि उक्तवान् खलु? सो अग्रे किम् इदानीम् अस्मिन् श्लोके किं करोति इत्युक्ते नाट् इवन् दोस् मेनि पीपल् शूराः अपि सन्ति इति सः पुनः एकवारम् अनुवदति। Okay. They want to, even everybody is ready to give them. Give up their life. He is more qualities of them. He is narrating even more qualities. Yuddha visharadaha ityukte nipunaha. Yuddhe samarthyam asti. Katham tatra yuddham karaniyam tadrisha samarthyam vikrama parakrama tadrisha janaha sainikaha santi iti vadati. So यथा भवती उक्तवती तत्र विसर्गलोपः अस्ति, सम्यक् उक्तवती। मत् अर्थे इत्युक्ते
समस्तपदम् एव तत् अस्मिन् स्तरे अपेक्षितं नास्ति Okay. समस्तपदस्य विभजनम् इति अपेक्षितं परीक्षायां न अपेक्षितम् अस्तु वा ज्ञानार्थं तत्र मद् अर्थे मत् इति मत् अर्थे तत्र जश्वं भवती सम्यक् उक्तवती तत्र नित्यम् भवति नित्यसन्ति अस्मत् नित्यं शब्दस्य मत् इति आदेशः समस्तपदस्य नियमानुसारेण तत्र मदर्थे इति भवति अस्तु वा ओके अस्तु अस्तु अग्रे अग्रे किम् अस्ति तत्र व्याकरणशास्त्रेण वदति वा अन्ये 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 अकार अन्ये व्याकरणांशः अन्ये अन्ये दट् इस् अन्ये सप्तमी विभक्ति इदं शब्दः न सप्तमी विभक्ति एकवारं चिन्तयतु he is just listing all the with all विशेषणम् अस्ति क्रियापदं किम् अस्ति तत्र क्रियापदं नास्ति सो किं स्वीकुर्मः तत्र सन्ति इति स्वीकुर्मः बिकास् he is listing all of them so all in प्रथमा विभक्ति ओके सो बहुवचने अन्यः अत्र अव्ययः वा एकवारं एकनिमिषं स्मरन्तु सर्वनामशब्दः अस्ति चेत् तत्र बहुवचने दट्स् व्हाई दे आर कैटेगराइज्ड एज सर्वनामशब्दः किमर्थम् इत्युक्ते विभक्तिरूपाणि समानानि भवति इति सर्वशब्दस्य कथं भवति सर्वं सर्वौ सर्वे खलु सर्वे बहुवचने सर्वे भवति even though it's akaranta shabda it's not rama shabdavat ramaah asti parantu sarva shabda is sarvanama shabda sarve bhavati tadrisham anya shabdah api sarvanama shabdah so anya bahuvachane anye bhavati like sarva shabdavat smarantu astu va sarvanama shabda anye means here other satyam okay. So that's why you are getting mixed up with Saptami Vibhakti, but Sarvanama Shabda asti chet tatra tatra api pashyatu kaha asti kim shabdah asti Sarvanama Shabda kadam bhavati kaha kau ke bhavati not kaha kalu ke pullinga shave ke bhavati astu va astu mahode अन्ये प्रथमा विभक्ति सर्व अन्य शब्दः बहुवचनं प्रथमा विभक्ति सर्वनाम शब्दः द्वयमपि सर्वनाम शब्दः एव तस्य दे हैव अ बहुवचनं समानानि भवन्ति ओके च अव्ययपदं बहवः बहु उकारान्तः पुल्लिङ्गः आकार बहुवचनं प्रथमा विभक्ति सम्यक् सम्यक् मदर्थे मत् we have to split it or not मदर्थे व्याकरणं no you don't have to once you have a samasta padam chintayatu aswas it is combined as one padam eva even though two padam once it is joined it is combined as one padam eva aswa मदर्थे मदर्थे means for me there is a big difference between sandhi and samasa mahodaya sandhi asti chet tatra pashyatu tatra kutra asti तत्र दर्शयितुं न शक्नोमि परन्तु why you cannot vibhajanam kartum न शक्नोति इत्युक्ते if you split the samasta padam the purva padam is a pratipadikam is attached to the uttara padam so if you split it cannot technically you cannot have a pratipadikam only padam can be qualified to be listed written in any sentence it can be a nama padam or it's always a padam even avyayam is also a padam so because of its avyayam it is no vibhakti vikarah na bhavati parantu avyayam api padam eva so it's not a pratipadikam so that's why the madarte if you vibhajanam karoti chet mat iti padam nasti
anta padam asti Okay. cheti only you can say antah. So madarte you combined as it's for transformation of the padam when you are joined together samasa padam it treated as one entity. Avagatam va Okay. mahodaya? Avagatam Mahodaya. Madarte. अस्तु Arte. तत्र त्रिशूराः त्यक्तजीविता all अकारन्त अकारगण पुल्लिङ्गः बहु शूराः बहुवचनं प्रथमा विभक्ति एव अस्तु देन् मदर्थे अव्ययपदम् अकारान्तः पुल्लिङ्गः अकारान्त पुल्लिङ्ग सप्तमी विभक्ति ओके परन्तु अर्थः कः इति मदर्थ इति अकारान्तशब्दः रामशब्दवत् मदर्थे परन्तु अर्थः कः इत्युक्ते मम कृते इति अर्थः अस्तु वा मम कृते ओके चाव्ये प्रतिपदार्थस्य मम पठति वा अन्ये इतरे बहवः बहवः मीन्स् विविधानि नैके ओ बहवः मीन्स् न एके ओके न एके सम्यक् न एकः मीन्स् एकः न एकः मीन्स् अनेकः मेनी पीपल किञ्चन मनुष्याः वीराः we can tell किं महोदय कञ्चन वीराः बहवः बहवः वीराः कञ्चन वीराः मीन्स् निश्चितं नास्ति चिच्चन प्रयोगस्य नियमः कः निश्चितं नास्ति तत्र कञ्चन मीन्स् सम् वीरास् बट् इट्स् बहवः मीन्स् न एकः अनेक वीराः ओके शूराः वीराः मदर्थे मम कृते त्यक्तजीविताः अर्पितप्राणाः नानाशस्त्रप्रहरणाः बहुशस्त्राः युद्धविराधः समरनिपुणः समर इति पदस्य अर्थः कः इति समरे इत्युक्ते युद्धे इति अर्थः अस्तु युद्धे समानार्थी निपुणः युद्धे निपुणाः तत्र अनन्तरं किम् अस्ति विशारदः इत्युक्ते निपुणाः समर्थाः विशारदः समर्थाः अर्पितप्राणाः प्राणान् अर्पयितुं शक्नोति इति अर्थः प्राणान् अर्पयितुं शक्नुवन्ति इति अर्थः ओके बहुशस्त्राः अनेकशस्त्राः शस्त्रम् नानाविधानि शस्त्राः अत्र किम् नानाविध मीन्स् बहु शस्त्र बहूनि आयुधानि उपयुज्य युद्धं कर्तुं समर्थः अवगतं महोदय just explaining all the qualities of the shuras in that कुरुक्षेत्रे के सैनिकाः सन्ति तत्र इति सः दुर्योधनः तत्र वदति क्रियापदं सन्ति प्रथमा अन्ये बहवः शूराः त्यक्तजीविताः नानासहस्राः सर्वे युद्धविशारदाः सप्तमो मदर्थे सरलमेव कथं भवति के सन्ति अन्ये सर्वे विशेषणं अन्ये सर्वे च सन्ति कीदृशाः अन्ये शूराः अन्ये सर्वे पुनः कीदृशः अन्ये नानाशस्त्रप्रहरणाः अन्ये सर्वे पुनः कीदृशाः त्यक्तजीविताः अन्ये सर्वे तदपि सम्यक् पुनः कीदृशः अन्ये क्रमेण वक्तुं शक्नोति महोदय इट्स् आल् लिस्टिङ्ग् अस्तु वा कस्य कृते मदर्थे त्यक्तजीविता मदर्थे त्यक्तजीविताः
अस्तु वा ओके अस्तु महोदय कति अन्वय सन्ति बहवः सन्ति बहवः सन्ति तावदेव अस्तु वा ओके सरलमेव खलु सरल बहु सरलम् अन्वयः पठति वा अन्ये बहवः शूराः सर्वे नानाशस्त्रप्रहरणाः युद्धविशारदाः मदर्थे त्यक्तजीविताः सन्ति अस्तु सम्यक् अस्ति खलु सम्यक् अस्ति कुत्रापि प्रश्नः अस्ति वा तत्र मदर्थे त्यक्तजीविताः इत्युक्ते तत्र त्यजति समरे त्यागं कर्तुं शक्नोति देहं त्यागं करणं कर्तुं सिद्धाः इत्युक्ते दे आर् रेडी टु गिव् अप् देयर् लैफ् इति अर्थः अस्तु तत्र कुत्रापि प्रश्नः अस्ति वा महोदय नास्ति अस्तु अस्तु वा अग्रे अग्रे तत्र तात्पर्यं पठतु महोदय मम कारणेन प्राणत्यागं कर्तुं वसद्धाः इतरे अनेके तत्र कङ्कणदोषमस्ति वा महोदय आमां महोदय क्षम्यतां तत्र किं भवति मम कारणेन प्राणत्यागं कर्तुं सिद्धः एव क्षम्यताम् तत्र वकारस्य कापि वकारः सिद्धः तत्र वकारः न भवति इकारः योजयतु अस्तु वा अपि इतरे अपि क्षम्यताम् अनेके शीरा वीराः इदानीं क्षम्यताम् एतन्निमित्तं तत्र परिवर्तनं करोमि अस्तु वा अनन्तरं किमस्ति सर्वे अपि भवति खलु अत्र सर्वे अपि किम् अभवत् सर्वे अपि विविधैः आयुधैः युद्धमानाः संग्रामनिपुणाः that is युद्ध समग्रनिपुणाः अस्तु इदानीं सम्यक् अस्ति वा अस्ति महोदय पुनः एकवारं पठति वा पठामि मम कारणेन प्राणत्यागं कर्तुं सिद्धाः इतरे अपि अनेके वीराः सन्ति ये सर्वे अपि विविधैः आयुधैः युध्यमान संग्रामनिपुणाः च अस्तु सम्यक् अस्ति वा अस्ति अत्रापि टङ्कणदोषः अस्ति युध्यमानः इति भवति अस्तु वा युध्यमानः धन्यवादः तत्र नमस्ते महोदय नमस्ते महोदय कीदृशं पदं युध्यमानः शाणिच् प्रत्यय किमर्थं शाणच् युद्धे आत्मने युध्यते आत्मनेपदे धातु अस्तु बहु सम्यक् महोदय अस्तु अवगतं वा इदानीम् एकः श्लोकः अभवत् महोदय वनमाली महोदय अस्तु वा सरलश्लोकः एव तत्र सर्वे प्रथमाविभक्त्याम् अस्ति अस्तु तत्र अन्वये तत्र पश्यतु अन्ये बहवः शूराः सो दुर्योधनः वदति पूर्वश्लोके किम् अभवत् he was listing all the warriors now he is adding more information to the warriors शास्त्रप्रकरणाः अनन्तरं युद्धे प्राणत्यागं कर्तुं सिद्धाः अनन्तरं युद्धे निपुणाः so he is listing all the qualities of the warriors तावदेव सरलश्लोकः एव
पुनः एक अग्रिमश्लोकमपि पश्यामः। अस्तु वा? भवती इदानीं तत्र पठतु। एतदपि सरलमेव, बहु सरलं। भवती पठति किम्? अपर्याप्तं धन्यवादः महोदय। ददस्माकं बलं भीष्माभिरक्षितं पर्याप्तं तिदमेतेषां बलं भीमाभिरक्षितं। बहु सम्यक्। पदच्छेदं कर्तुं शक्नोति वा? पर्याप्तं तद् अस्माकं बलं भीष्म अभिरक्षितं। सम्यक्। पर्याप्तं तिदं This is tricky one. तिदमे तु इति एतेषां तत्र योजयति। श्लोके छन्दस् मीन्स् यु हाव् अ मीटर्, इट् हास् सम् नियमः अस्ति। इट् हास् टु फालो दिस् मेनी अक्षरास् इन् ईच् पाद, सो दे आड् तु हि वि तादृश तत्र तु दे आड् दोस् कैण्ड् आफ् लिटिल् वर्ड्स्। ओके, सो तु इदं त्विदं तत्र अस्ति। तु इदम् एतेषां। ओके, तु इदम् एतेषां। इदानीं बलं सन्देहे नामानि भीमाभिर् क्षम्यतां, सन्देहे न कः सन्देहः? तत् अनुस्वारः अस्ति चेत् एव्रिवेर् यु सी अनुस्वार यु हाव् टु पृथक्, तत्र अनुस्वारसन्धिः सरलसन्धिः एव। अस्तु, प्रथमं किं करोति तत्र सामान्यार्थः पठतु। भीष्मेन आश्रितम् अस्माकं सैन्यम् असीमितम् अस्ति, परन्तु भीमेन आश्रितं पाण्डवानां सैन्यं सीमितम् अस्ति। सीमितं मीन्स् इत्युक्ते किं? दुर्योधनः वदति खलु, अस्माकम् इत्युक्ते कौरवाणाम् इति अर्थः। अस्तु वा? दुर्योधनः किं वदति? सैन्यम् अस्ति। सीमा इत्युक्ते लिमिट्, देर् इस् अ लिमिट्। सीमा असीमितं न विपरीत, लिमिट्लेस्। अस्माकं सैन्यं, ही इस् ब्रागिङ्ग् अबौट् इट्। अस्माकं सैन्यम् अपरितम् अस्ति। भीमेन आश्रितम् इत्युक्ते भीमेन पालितं। He is maintaining the army, right? Bhima is the head of the army here. Bhishma is the Kaurava for Kaurava. So he is saying our organized by the Bhishma's army is so powerful. It has no limit up. It's limitless. And then on the other end, what Bhima's army is limited. Astu. इदानीं सन्धि आश्रितं मीन्स् आश्रयः मीन्स् आश्रितं मीन्स् पालितम् इति। सो कथं वदामः? under the control of, under managing, he managed by him. तत्र पदच्छेदः कथम् अस्ति? यत्र कुत्रापि अनुस्वारः अस्ति चेत् तत्र अनुस्वारसन्धिः, पृथक् मकार मकार इति तत्र लेखनीयम्। अनन्तरं तत्र तदस्माकं तत्र जश्वम् अस्ति। अस्तु वा? अनन्तरं दिस् इस् द ट्रिकी वन्। तु इदं तत्र यण् सन्धिः अस्ति, रैट्? उकारः प्लस् इकारः यकारः त्विदम्। उकारः प्लस् इकारः यकारः अस्ति तत्र। सम्यक् वा? अस्तु, अनन्तरं किम् अस्ति? एतेषामपि तत्रापि अनुस्वारसन्धिः अस्ति। अनन्तरं तत्र अस्मिन् स्तरे समस्तपदस्य विभजनं न अपेक्षितं। सम्यक् स्मरन्तु, ज्ञानार्थमेव तत्र लिखितम् अस्ति। भीष्मेन रक्षितम् इति समस्तपदमस्ति। तत्र पश्यतु, भीमा अभिरक्षितं, भीष्माभिरक्षितं, भीष्मेन अभिरक्षितम् इति तत्र समासः अस्ति। पृथक् तत्र कुर्मः चेत् कः सन्धिः अस्ति तत्र? भीष्म प्लस् अभिरक्षितं सवर्णदीर्घ सन्धिः अस्ति। परन्तु पदस्य विवरणं तत्र करणीयं चेत् तत्र पृथक् न करणीयं। किमर्थम् इत्युक्ते, once you break the samasa, once the samasa happens, it becomes a one entity. It's like bundling two papers together and sticking into one note. Tadrisham chindayatu. Once you break it, it cannot be a padam.
So the first is in a pratipadikam. Bhishmaha eva padam. Bhishma is a pratipadikam. So you don't have to break it. It's all combined together as ekam eva padam. Astu va avagatam. ज्ञानार्थं तत्र विभजनं कृत्वा तत्र सवर्ण दीर्घ सन्धिः अस्ति इति तत्र लिखितम्। अस्तु, अवगतम् इदानीम्? अस्तु, इदानीं किं कुर्मः? व्याकरणांशाः पश्यामः वा? तत्र वदति वा महोदय? वामतः दक्षिणपर्यन्तं गच्छति वा? तत्र अपर्याप्तं तत्र चिनोतु। Aparyatam. So it's a very, I will give you a hint. Balam iti ityukte asmin sandarbhe kaha artha? Balam ityukte sakshat balam nasti. Sainyam iti artha. So asainyam iti artha. Sainyam kidrisham padam. Balam kidrisham balam. Balam is balam napumsalinga padam. Astu va? So visheshna napumsalinga padam will be napumsalinga padam eva. So it's very simple. So paryaptam, aparyaptam, bhishma abhi rakshitam, kim abhi rakshitah iti tap pratyayah. Vayam janimah tap pratyayah asti chet trishu lingeshu bhavati visheshanatvena bhavati. Balam iti padasya visheshanam asti tasmat padani kimapi sashi vibhakti asmakam asti anantaram etesham asti. Prithak kritva anye padani Napunsalinga padani eva. Kimartham? It's defining about the sainyam. Astu, avagatam va mahodaya? Idanim vadato aparyatam. Avagatam. Tat atra asti. Tadapi napunsalinga padam eva. Sarvanama padam api napunsalinga padam eva. Visheshanam eva kalu. Astu. Idanim vadatu aparyatam. अपर्याप्तं बल अकारान्त नपुंसकलिंग प्रथमा किमर्थं प्रथमा विभक्त्याम् अस्ति किमर्थं नपुंसकलिंग पदम् अस्ति चेत् प्रथमा द्वितीया समानमेव भवति खलु परन्तु द्वितीया किमर्थं नास्ति तत्र द्वितीया अपर्याप्तं तत् अस्ति न किमर्थं प्रथमा विभक्त्याम् इति वयं वदामः किमर्थं द्वितीया विभक्तिः नास्ति बलं प्रथमायां द्वितीयायां समानम् एव परन्तु अस्मिन् सन्दर्भे प्रथमा इति स्वीकृतवन्तः किमर्थं प्रथमा इति दट् इस् एकनिमिषं वदन् भीमाभिरक्षितं दट् इस् तत्र त्यप्रत्ययः अस्ति न लघु लघुवाक्यं किं बलम् एव अस्ति बलम् अनन्तरं कीदृशं बलं भीमाभिरक्षितं किमपि तत्र योजयामः सो किमर्थं प्रथमायाम् अस्ति इत्युक्ते तत्र क्रियापदं किम् अस्ति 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 अकर्मकः धातु लघुवाक्यं किं बलम् अस्ति अकर्मकः धातु अस्ति चेत् तत् कर्मपदं भवितुं न अर्हति बलमेव अस्ति तस्मात् प्रथमायाम् अस्ति अवगतं वा महोदय अवगतम् किमपि तत् कुत्रापि क्लेशः अस्ति चेत् क्रियापदम् एव प्रथमसोपानं क्रियापदं स्वीकरोतु तस्य कारकः कथं भवति सम्बन्धः कः इति तत्र चिन्तयति चेत् विभक्ति कथं भवति इति सम्यक् ज्ञानं भवति अस्तु वा अस्तु महोदय क्रियापदमेव प्रथमसोपानं क्रियापदमेव तत्र अन्वेषणं करणीयम् अस्तु वा ओके अस्तु इदानीं एतदपि एषः अपि सरलः श्लोकः एव अस्तु विशेषणानि सन्ति तदपि नपुंसकलिङ्गपदम् अनन्तरं किम् अस्ति अस्माकं कीदृशं पदं वदति वा षष्ठी विभक्ति बहुवचनं सम्यक् सर्वनामशब्दम् अस्तु वा अस्मत् शब्दम् अस्तु इदम् आल्सो सर्वनामशब्दम् इदं मकारान्तकं नपुंसकलिङ्गम् एतेषां सर्वनामशब्दम्
षष्ठी विभक्तिः अस्तु षष्ठी विभक्ति तु अव्ययम् अनन्तरं प्रतिपदार्थः तत्र पठति वा महोदय वनमाला पठति वा अस्माकं कौरवाणां भीष्माभिरक्षितं भीष्मेण रक्षितं भीमाभिरक्षितं भीमेन रक्षितं तद्बलं तत्सैन्यम् अपर्याप्तम् अपरिमितम् असमर्थम् एतेषां पाण्डवानां पर्याप्तं परिमितं समर्थम् अस्तु इदानीम् अस्माकम् इत्युक्ते कौरवाणां किमर्थं कौरवाणाम् इति वक्तुं शक्नुमः अस्माकम् इत्युक्ते किमर्थं कौरवाणाम् इति वक्तुं शक्नुमः किमर्थम् इत्युक्ते पूर्वश्लोके दुर्योधनः वदति अस्तु अस्माकं दुर्योधनः वदति चेत् अस्माकम् इत्युक्ते कौरवान् अस्तु वा अनन्तरं एतस्मिन् श्लोके सूक्ष्मः अर्थः अस्ति अपर्याप्तम् इति पदस्य अर्थद्वयम् अस्ति तत्र पश्यति चेत् व्याख्यानं पश्यति चेत् अर्थद्वयं कर्तुं शक्नुमः विपरीत अर्थः अस्ति अपरिमितम् इत्युक्ते अनलिमिटेड पवर् वी हेव् इति वक्तुं शक्नुमः विपरीत अर्थः मीन्स् असमर्थ मीन्स् नाट् स्किल्ड so some vyakyanam says Bhishma Duryodhana is so scared so he is also degrading himself because of his fear he is saying the other way so there are binna pakshah asti kalva parantu because Duryodhana is saying this he is so boasting about himself he is so headstrong. So we are going to take this route and then take this artha aparimitam. So he is bragging about his army, but the other way is also possible. Artha dvayam. That's why the exact word is picked from there. In the Asmin Shloke, kimartham that word because that word can signify if you take the opposite meaning. So he is saying our sainyam is not qualified, skilled. Samarthyam ityukte kim? Qualified, skilled. Asamartyam viparita arthah asti chet tatra asamartyam. So he is scared and then he is saying that tadapi vaknum shaknumah manasi nidayatu paranta asmin vayam kim kurmah just Duryodhana vadati. So he is always more confident about his army. Astu va avagatam va astu idanim avagatam इदानीं किं कुर्मः सरलश्लोकः भवती करोति वा अन्वयं कर्तुं शक्नोति वा महोदय क्रियापदम् अस्ति अन्म्यूट् करोतु आल् विशेषणमेव किम् अस्ति तद्बलम् अस्ति बलं किम् अस्ति तद्बलम् अस्ति अनन्तरं कीदृशं बलम् अपर्याप्तं बलम् ओके भीष्म पुनः कीदृशं बलं भीमादिरक्षितं बलम् अनन्तरं केषां बलम् अस्माकं बलं कौरवाणां बलम् फर्स्ट लाइन इज अबाउट हिम सेइंग इट द सेकंड लाइन ही इज सेइंग अबाउट पांडवस द फर्स्ट वन ही इज टॉकिंग अबाउट हिज सैन्यम. The second one, let's go to the second one. The second one, kim asti tadapi balameva. Balam asti. Anantara kidrisham balam. So first one is saying aparyaptam. The second one he is saying paryaptam. He is saying so who is managing the army and then what type of army and then whose army. That's all. Whose army, what type of army, who is managing it. So भीष्मेन रक्षितं भीमेन रक्षितं रक्षितः तप् प्रत्ययः अस्ति तत्र अस्तु वा अवगतं वा पुनः कीदृशं भीमेन रक्षितं
अनन्तरं सरलश्लोक एतेषाम् केषाम् येषां एतेषाम् बलम् इत्युक्ते एतेषां बलम् पाण्डवानां बलम् पाण्डव अवगतं वा? ओके एतदपि सरलमेव। अन्वयः कथं भवति? पठति वा महोदय? अपर्याप्तं तत् अस्माकं बलं भीष्माभिरक्षितम् अस्ति तु पर्याप्तम् इदम् एतेषां बलं भीमाभिरक्षितम् तावदेव। इदम् एतेषाम् तत्रापि योजयितुं शक्नुमः। एतेषाम् इदं बलमपि सम्यक् अस्तु वा? एतेषाम् इदम् आल् विशेषणम्। इदं बलं भीमाभिरक्षितम् आल् विशेषणम् अस्तु। इदानीं किं कुर्मः? तत् तात्पर्यम् अस्ति खलु, तत्र अर्थद्वयं स्वीकृत्य तत्र कथं भवति इति पश्यामः वा? प्रथमार्थ कः? तत्र अपरिमितम् unlimited iti positive. We will took the positive note and then tatra patatu. भीष्मेण पालितं कौरवाणां तत्सैन्यम् अपरिमितं विद्यते परन्तु भीमेन पालितम् इदं पाण्डवानां सैन्यं परिमितम् अस्ति अस्तु। अपरिमितं विपरीतार्थं स्वीकुर्मः चेत् कथं भवति? पठतु महोदय। यद्यपि अस्माकं सैन्यस्य रक्षकः भीष्मः तथापि सैन्यमिदम् असमर्थम् पाण्डवानां सैन्यस्य रक्षकः यद्यपि भीमः तथापि तत्सैन्यम् अत्यन्तं समर्थम् इति मम प्रतिभाति। गूढार्थः अस्ति अस्तु वा? गूढार्थः अस्ति। So he is scared and then he is saying this. So तादृशं वक्तुमपि शक्नुमः अस्तु। तदेव तात्पर्यम् अस्तु। तत्र विद् धातुः विशिष्टधातुः अस्तु वा? धातु गणः पञ्च वा चत्वारः गणाः सन्ति। सामान्य अर्थः विद्यते इत्युक्ते सन्ति, अस्ति, भवति इति। परन्तु ज्ञानार्थमपि ज्ञान अर्थः अपि अस्ति। तत्र अस्ति इति स्वीकृतवन्तः। प्राप्नोति इति अर्थः अस्ति। इफ् यु टेक् विद् अष्टाध्यायी मध्ये तत्र गच्छामः चेत् तु विशिष्टधातुः। So you cannot just by so vidyate ityukte asti iti swikurtum na shaknumah astu. So because I have one other tatra kimartam etat vadami ityukte tatra subhashit tatra agre pashyamah क्षम्यतां कुत्र अस्ति तत्र पश्यतु। पूर्वमेव पूर्वसिद्धता न कृतवती, क्षम्यताम्। तत्र विद् धातुः अस्ति चेत् किमर्थम् एतत् वदामि इत्युक्ते तत्र अग्रे पश्यामः। विद् इति सामान्यतया अस्ति। तत्र पश्यति चेत् विद् धातु दिवादिगणे पूर्वमेव उक्तवती खलु महोदय, रमा महोदय, गतकक्षायां दिवादिगणः इत्युक्ते चतुर्थगणः अस्ति चेत् तत्र किं भवति? चतुर्थगणः आनः यकारः पूर्वं यकारः भवति। That's why you see all the chaturtha gana tatra gachyati chet chaturtha gane ददाति vikarana pratyayः इति प्रत्ययः एव। तत्र विद् प्लस् विकरण प्रत्ययः यकारः भवति, अनन्तरम् एव तिङ् प्रत्ययः भवति। So सामान्यतया that's why in fourth gana you will see yakarah, so you cannot confuse with karmani prayogah अस्तु वा? चतुर्थ गणे अस्ति चेत् यकारः भवति। So with धातुः अस्तु। पूर्वम् उक्तवती विकरण some ganas gets vikarana pratyaya before the thing pratyaya अस्तु। विद् धातु अस्ति चेत् तत्र अस्तु दिवादिगणे एव एक्सिस्ट् इति अर्थः। परन्तु तत्र दुदादिगणे अस्ति चेत् तत्र प्राप्नोति इति अर्थः अस्ति। ज्ञानार्थः विद्यते, ज्ञान अंडरस्टैंड लर्न अस्ति। सो देयर आर सो मेनी लाइक इट इज इन I think 6 ganas, 5 ganas. So very unique. तत्र स्मरतु अस्तु वा? So don't get tricked. विद्यते means it's तादृश अर्थः। think meditate अपि अर्थः अस्ति अस्तु। सामान्य प्रयोगः understand and भवति प्राप्नोति, it's these three are very common अस्तु। अवगतं वा? अवगतं महोदय।
किमर्थम् एतत् तत्र पश्यतु अग्रे पश्यामः सम्यक् सुभाषितमस्ति तत्र रुक्मिणी महोदय भवति तत्र विद्यते इति भवति वा न न न अस्तु तात्पर्यं तत्र स्वीकुर्मः लभन्ते अस्ति खलु तत्र सामान्यर्थक विन्द्यते इति तत्र अहं स्वीकृतवती विन्द्यते विद् धातुः एव परन्तु अस्मिन् सन्दर्भे विन्द्यते ओके प्रथमं पश्यामः अस्तु वा सो किमर्थम् एतं पदं प्रथमं पठतु महोदय रुक्मिणी महोदय पठितुं शक्नोति वा अस्तु महोदय यः प्रीणयेत् सुचरितैः पितरं सपुत्रः पुत्रो यद् भर्तुरिव हितमिच्छति तत् कलत्रं तन्मित्रमापदि सुखे च समक्रियं यद् एतत् त्रयं जगति पुण्यकृतो लभन्ते सम्यक् इदानीं किं कुर्मः यः प्रीणयेत् सुचरितैः सः पुत्रः यद् भर्तुः इव हितम् इच्छति तत्कलत्रं तन्मित्रम् आपदि सुखे च समक्रियं यद् एतत् त्रयं जगति पुण्यकृतः लभन्ते बहु सम्यक् परन्तु एतत् द्वयं वक्तुम् इच्छामि तत्र भर्तुः इव अस्तु वा भर्तुः एव इव नास्ति इव इति भवती उक्तवती अनन्तरं तद्मित्रं तत्र तन्मित्रं नास्ति तत्मित्रम् अस्तु वा तद्मित्रं किं तत्र पश्यामः किमर्थं प्रथमं सामान्यार्थः पठति वा सद्गुणेन जनकं सन्तोषयितुं पुत्रः पत्युः शुभमेव वाञ्छितुं पत्नी विपदा उन्नतिकाले च समानगुणं दर्शयितुं स्नेहितः ये सत्कार्यं कुर्वन्ति ते एव विन्दन्ते बहु सम्यक् सो सुभाषितकारः विषयत्रयं वदति प्रथमवाक्यं किं पितरं प्रीणयेत् सन्तोषयति सद्गुणेन पितरं सन्तोषयति अनन्तरं पत्युः हितमेव इच्छति पत्नी अनन्तरं विषयद्वयम् अनन्तरं तृतीयविषयकः स्नेहितः सुखमपि वा किमपि भवतु समानगुणं दर्शयति इत्युक्ते गुणस्य विकारः नास्ति गुणं समानगुणमेव किमपि भवतु तस्य परिस्थितिः अस्तु वा तदेव क्षेत्रे किमर्थं तत्र विन्दते इति अहं योजितवती इत्युक्ते तत्र भिन्न अर्थाः सन्ति इति भवती स्मरन्तु तस्मादेव पूर्वस्मिन् श्लोके किं पठितवन्तः विन्दते इत्युक्ते भवति अस्ति इति स्वीकृतवन्तः इदानीम् अस्मिन् सन्दर्भे किं भवति अर्थः कः भवति तत्र विपरीतमस्ति इति दर्शयितुम् इष्टवती तस्मादेव तत्र विन्दते इत्युक्ते लभन्ते इत्युक्ते प्राप्नुवन्ति इति स्वीकुर्मः तत्र तदपि सम्यक् परन्तु जानन्तु तस्मादेव तत्र अहं लिखितवती सो ये सत्कार्यं कुर्वन्ति ते एव प्राप्नुवन्ति इति तत्र तात्पर्यमस्ति अवगतं वा तत्र पदच्छेदः तत्र पश्यतु तत्र यत्र कुमपि बिन्दुः अस्ति चेत् तत्र अनुस्वारसन्धिः अनुस्वारस्य मकारः योजयित्वा तत्र अनुस्वारसन्धिः अस्तु वा अनन्तरं भवती पूर्वमेव लोपः अस्ति अनन्तरं तत्र
यत् भर्तुः भर्तुः इति कीदृशं पदम् Okay. तत् भर्तुः न श्रूयते महोदये, न श्रूयते. श्रूयते वा षष्टि श्रूयते वा न वा श्रूयते. पूर्वं श्रुतवती वा किमपि अहम् उक्तवती पूर्वं No, श्रुतवती no, no. But just now I couldn't hear. Yeah, अस्तु अस्तु it's my internet. It's not. अस्तु तत्र अहं पठामि. अहं पठामि. तत्र पठति वा यः प्रीणयेत् सुचरितैः पितरम् अनुस्वारसन्धिः, सः विसर्गलोपसन्धि, पुत्रः उत्वं, विसर्गसन्धि उत्वं, then यत् भर्तुः एव, जस्त्वम्, okay, रेफादेशः, it's not भर्तुरिव, it's भर्तुरेव. तत्र अवधानं ददातु किमर्थम् एव is emphasizing एव only his benefit. Yes, yes, only, eva, not eva. anything else. So, Yes, emphasizing. yes. अस्तु हितम् इच्छति तत् कलत्रं तत् मित्रम् अनुनासिकसन्धिः, तत् मित्रं कृतं स्तन्मित्रं, then आपदि सुखे च समक्रियम् अनुस्वारसन्धिः, and then यत् एतत् त्रयम् again अनुस्वारसन्धिः, जगति पुण्यकृतः उत्तम लभन्ते. बहु सम्यक् अस्तु अनन्तरं तत्र किमपि वक्तुम् इच्छति अनुनासिकसन्धिः पुनः एकवारं स्मरन्तु पदान्ते अस्ति चेत् वर्गीयव्यञ्जनानि अस्ति चेत् परवर्णः अनुनासिकः अस्ति चेत् अनुनासिकसन्धिः अस्तु वा इट् इस् मकारः इस् अनुनासिकसन्धिः अस्तु क्षम्यताम् अनुनासिकवर्णः so if you have paravarnah anunasikvarnah the purvarnah is changed to anunasika that's why takarasya nakarah bhavati tasmin varge takarasya anunasika varnah kah nakarah ta so it's very simple rule so every time you see it in the real shloka what niyama what rule then it will samyak manasi tishtati astu va अनुस्वारः परवर्णः अस्ति क्षम्यताम् अनुनासिकवर्णः परवर्णः अस्ति चेत् पूर्ववर्णः तस्मिन् वर्गस्य अनुनासिकः भवति that's why तकारस्य तन् भवति अवगतम् महोदय एतत्त्रयं तत्र also अनुनासिका आगन्तुम् एतत्त्रयं तत्र विकल्पेन अस्ति कदा अनुनासिका एतत्त्रयं जगति we can pronounce but ta is not anunasika सन्धि एव नास्ति तत्र okay किमर्थं सन्धि so संयुक्ताक्षरं त्र is a संयुक्ताक्षरं so you have to split it it plus ra so takaraka plus takaraka is there any rule to do the sandhi there is no rule but takara dvayam asti aswa you cannot try is not a letter it's a combination of two letters samyuktaksharam chakarah takarah nyakarah are samyuktaksharam different way of writing two letters combined together aswa avagatam va mahodaya तत्र सन्धिः नास्ति किमर्थम् इत्युक्ते तकारद्वयम् अस्ति there is no rule of sandhi that says you can combine two takara एतत् त्रयमेव भिन्नरीत्या तत्र लिखितम् अस्ति you can विभजनं कृत्वा तदपि सम्यक् you have split it here एतत् त्रयं परन्तु तत्र सन्धिः नास्ति अवगतम् अस्तु इदानीं किं कुर्मः तत्र so wrote it in a separate तत्र लिखितं भिन्न पृथक् वाक्यं लिखितं so it's very simple यः प्रीणयेत् सः यः सुचरितैः प्रीणयेत् सः पुत्रः वाक्यम् एकं वाक्यम् अस्ति अनन्तरं भर्तुः इदमेव इच्छति तत् कलत्रम् अस्तु कलत्रम् इति नपुंसकलिङ्गपदम् इत्युक्ते कः अर्थः सो पत्नी इत्युक्ते
दीर्घ ईकारान्तः भार्या इत्युक्ते दीर्घ आकारान्तः स्त्रीलिङ्गपदं समानार्थः पर्यायपदं कलत्रम् इत्युक्ते अपि पत्नी एव परन्तु नपुंसकलिङ्गपदम् अस्तु अस्तु महोदय अस्तु अनन्तरं द्वितीयवाक्यं किं वदति हितमेव भर्तुः हितं भर्ता इति ऋकारान्तशब्दः भर्तुः हितम् इति षष्ठीविभक्ति भर्तुः हितमेव इच्छति तत् कलत्रं किमर्थं तत् इति नपुंसकलिङ्गं कलत्रम् इस् नपुंसकलिङ्गपदं सो तत् कलत्रं नाट् सा कलत्रं तत् कलत्रम् अस्तु वा अनन्तरम् आपति सुखे वै समगुण समक्रियं दर्शयति तन्मित्रम् एतत्त्रयं सरलमेव इदानीं व्याकरणांशाः वक्तुं शक्नोति वा महोदय रुक्मिणी महोदय ओके अस्तु महोदय यः सः it is the yaha saha that combination and then preenayet धातुः कः भवति यद् शब्दः अकारान्त पुल्लिङ्गः दकारान्त पुल्लिङ्गः सर्वनामशब्दः प्रथमविभक्ति एकवचनं then hitam how come you went to hitam preenayet no next word is preenayet तत्र भिन्न भिन्न प्रीणयत् एव भवति अस्तु भवती वदतु okay प्रीणयत् वदतु preenayet is ni dhatuh pri upasargah no महोदय प्री धातुः एव प्रीतिः प्री इति धातुः अस्ति okay प्री धातुः okay प्रीतिः तस्मादेव is this lot lakara no विधिलिङ्ग भवेत् विधिलिङ्ग तत्र आज्ञा विधिलिङ्ग I get confused okay विधिलिङ्ग प्रथमा विभक्ति एकवचनम् I mean there is no you don't say this for kriya padam so prathama purusha I'm on vacation mahoday चिन्ता मास्तु महोदय prathama purusha ekavachanam and then sucharitaiः sucharita akara सम्यक् पुल्लिङ्ग तृतीया विभक्तिः बहुवचनं क्षम्यतां सुचरितम् इति नपुंसकलिङ्गपदम् अस्तु ओके सुचारि ओके नपुंसकलिङ्ग तृतीया विभक्तिः बहुवचनं सम्यक् सः तत् शब्दः राइट शब्दः दकारान्त पुल्लिङ्गः प्रथमा विभक्तिः एकवचनं पुत्रः पुल्लिङ्ग न भवति बिकास् मित्रं कलत्रं all नपुंसक but अत्र पुत्रः it is a तत् अभवत् खलु तत् पूर्वमेव अभवत् पुत्रः अस्ति तत् सो यः सः एव अस्ति फार् पुत्रः यः सः ओके अस्तु so we've already finished okay so putrah akaranth pullingah prathama vibhakti ekavachanam so and then we have to yat dat asti tatra that's yeah so then both are all dakaranta napumsakalingah then bhartuh bhartru shabdah ऋकारन्त पुल्लिङ्गः षष्ठी विभक्ति एकवचनं बहु सम्यक् आपद् एव अव्ययं हितं हितम् अस्तु वदतु ओके हितं मकारान्त नपुंसकलिङ्ग
अस्ति द्वितीया विभक्ति No, एकवचनं akaranta eva. हित Hita. ओके Hmm. ओके अकारान्त नपुंसकलिङ्गः द्वितीया विभक्ति एकवचनं Samyak. इच्छति इच् धातुः इष् धातुः इष् रैट् इच्छति Samyak. इष् धातुः So idam ekam vaktum ichchami tatra hitam. How can you kadam janimah dvitiya bhaktiyam asti iti? Immediately check the kriya padam tatra. yes Kim इच्छति ichchati hitam ichchati. So spashtataya tatra karma padam asti. Kim ichchati kalatram kim hitam eva ichchati. Astu va? And one more thing, to get the karma padam, there is a thing. You cannot say just kim ichchati. Astu kartu karta kaha asti. You have to use it with the karta. Kimartam ityukte tatra yojayatu akarmaka dhatu asti chet tatra phalam patati parnam patati. Astu va? Tatra kim patati ityukte palam patati. So you will think it's a karma padam. If you just use the kim patati palam patati, so you are getting an answer. So how you will think that it is a karma padam. So that's why in order to the ambiguity, you have to avoid the ambiguity. Kimartam tatra tat karma padam nasti, because patati is a karmaka dhatu. Palam is just falling. So palam eva karta tatra. Palam patati akarmaka dhatu. So tatra napumsalingam asti. So you are using kim. So the kim doesn't mean kim patati ityukte, you won't get the right answer. So you have to use the with the karta. Palam kim patati. If you ask palam kim patati, because palam is the karta. You have to add the kim with the karta. Avagatam va? So that's why here if you say kim ichchati, you cannot say. Kalatram kim ichchati. Astu va? Avagatam va? So you don't अस्तु get अस्तु करत्रं किम् इच्छति भर्तुः हितम् एव इच्छति you see the difference? So don't Yes, get अस्तु महोदय एकः प्रश्नः सन्देहः भर्तुः एव हितं भर्तुः हितम् एव No, very important, very nice question. Some uttama prashnaha. Eva kutra yojaniyam iti niyamah asti. So wherever you put where, see that's the previous one you are emphasizing. Asuva. भर्तुः अस्तु So binnartha, it's very tricky. Bhartu eva itam ityukte only the husband. It's not only the husband. So bhartu itam. So bhartu and itam is a it's a combination sambandha. So I think that's more appropriate. Bhartuhu hitameva ichchati. I mean, she doesn't mean she wants to harm others, but bhartuhu So eva emphasis, no, eva, why it is emphasized there means only the good thing, not anything else. Yes, excluding anything else. So not a bad thing or any other thing she is not. So only that good thing of her husband. That's why it's her husband. Avagatam Mahodaya. Avagatam. Then tat is tad dakaranta napumsak kalinga pratama vibhakti ekavachanam mitram mitra akaranta napumsakalinga ekavachanam pratama vibhakti. Then apadi आपद शब्द है सेवन सप्तमी विभक्ति बहु सम्यक् प्रथम नो सप्तमी विभक्ति एकवचनं सुखे सुख लिंगम इट्स लिटिल ट्रिकी किम लिंगम आपदि आपद शब्द है इट शुड बी नपुंसकलिंग no, this is also Strilingam. Oh, apad. Strilingam. That's why it's little. Okay. Okay. And then sukhe Vipad api Strilingam. So this one should be Sambat asti kalu sambat dhanam.
Sambad api Dhanam, yeah. Srilinga padam. Trilingam. Oh, okay. Apad and Sampad, Sambad. Vipad, Apad. Astu. Okay. Something to learn every day. Sukhe akaranta pullingam Sukham. No. Sukham. sukham sukham. Oh, okay. So napumsakalingam saptami vibhakti ekvachanam. Anantaram. Cha avyayam samakriyam. Samakriyam is it avyayam here? No. Is it okay? So then it is akaranta napumsakalinga. Samyak. Napumsakalinga dvitiya vibhakti ekavachanam. No, dvitiya samakriyam No. alokayati or see samakriyam alokayati or how do you Samakriyam mitram tatra asti tatra kriyapadam nasti. okay, so it's a visheshanam, so it's visheshanam to mitra. Samakriyam. Okay, so then prathama vibhakti. Okay, so tatra no kartrupadam Kartrupadam mitram eva kalu. No, kartuhu mitram samakriyam alokayati na Tatra kriyapadam nasti. kriyapadam nasti. Samakriyam mitram ichchati tatra yojayamaha. Astu va? So okay. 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 So so samakriyam iti padasya arthah ka samana gunam darshayati yaha saha. Yaha samana gunam darshayati saha. Okay. Astu Okay. mitrasya sabhavah iti tatra darshayati. So it's not a karma, it's not an object of something. He is the Astu avagatam va mahodaya. Avagatam. That's why it's very always try the kriya padam and then how it is connecting with that padam. So kriya padam ichchati, mitram ichchati. Kidrisham mitram? Samakriyam mitram. Samakriyam mitram. Okay. Avagatam. Then yad tade both dakaranta sarvanama shabda napumsakalinga prathama vibhakti ekvachanam. Etadapi say tade etad trayam. No, etad is dvitiya vibhakti. Dakaranta पुल्लिङ्गः द्वितीया भक्ति किमर्थं भवती एव चिन्तयतु सोपानं किं द्वितीया भक्ति एव एतद् द्वितीया भक्ति किमर्थं तत्र द्वितीया भक्ति चिन्तयतु बिकास् लभन्ते अस्तु सम्यक् बहु सम्यक् प्रथमसोपानं लभन्ते अस्तु कः के लभन्ते पुण्यकृतः लभन्ते पुण्यकृतः किं लभन्ते किं लभन्ते एतत् त्रयं लभन्ते yes so it is स्पष्टतया तत्र अस्ति कर्मपदमेव कर्ता कः के पुण्यकृतः किं लभन्ते so there is a karmapadam if you add a kim to the karta you get an answer then that is the karmapadam okay so etat tritiya vibhakti trayam api traya shabdah no what is the shabda for traya three trayam three okay so that is also dvitiya vibhakti ekavachanam किमर्थं सम्यक् उक्तवती किमर्थं द्वितीया तत्र again labante it's a punyakritah labante kim labante trayam labante
Astu va? Not because of Trayam. Ah. Samyak. But Jagad Shabdaha, Dakaranta, so Pullingaha, I'm not Janami. Pullingaha, Saptami Vibhakti, Ekavachanam. Puna Is it Pullinga. Jagat, Jagati, Jaganti. Jagad Jagati, Jaganti? So, Like Patat, Patati, Patanti. Kadam Bhavati, Patat, Patati, Patanti. Jagat, Jagati, Jaganti. It's Bhavati Uktavati Kalu. Oh, it's confusing with the Kriya Padam. Patanti asti. Parantu Kriya Padam api Latlakare Bahuvachane Patanti asti. Parantu Shatu Pratya Patat Patati Patanti Bahuvachane asti. So Napumsalinge ava tatra asti. okay. It's so this Jagad is also Napumsakalinga. Jagatam. Okay. Okay. Napumsakalinga Saptami Vibhakti. Samyak. Ekavachanam. Okay. Samyak. And then Punya Punyakritaha. It's a little bit tricky. Punyakritaha, this is It's a little bit tricky. This is Takara a Shabdaha. Kritau Kritaha Bhavati. Astu va? okay. So Punyakrit Shabdaha Takaranta Pullinga Pratama Vibhaktihi Bahuvachanam. Samyak. Astu? Okay. Labhante Labhdhatuhu Atmanepadi Latlakara Pratama Purusha Bhavati. Bahuvachanam Pratama Purusha. Bahu Samyak. Avagatam va? Pratipatartaka Patati va Mahodaya? Okay. Suputraha Uttama Purushaha. Putraha. Putraha. Preenayet Toshayet. You said this is Vidili. Okay, I have to remember that. Then Bhartuhu Patyuhu Mitram Suhrid. Anantaram? Tadapi Suhrid is no, Suhrid Takaranta which Pullinga. Pullinga Sabdaha. So Suhrid is Takaranta. Okay. Okay. Pitaram Janakam Samakriyam Samana Charanashilam. Oh, Samana Acharanashilam. Okay. Samana Guna. Okay. Okay. So now I understand how it's a Visheshanam and not a Avagatam va Mahodaya? Dvitiyavadam. Okay. Sucharitaihi Sadacharena. So I'll read this both sides, Mahodaya. Apadi Kashthakale. And then the next one, Kalatram Bharya Sukhe Santoshakale. Then Ichati Kamayate. Kamayate. So this is the Kamayate is like a Karmani Prayogam. Astu? No. That's why Idanimeva Tatra Spasham Karami. That's why you get Oh, it is okay. It's one of those ganas. no. Okay. Okay. Atmanepadi. That's why Okay. I want to emphasize it because in the future, Okay. especially why you get this confusion, because with the dhatu Atmanepadi yate bhavati kalu. Okay. And also it's I think Nijanta Prayoga. That's what. No, not Nijanta. And also one more, remember, Nijanta Prayoge, Huh? it doesn't Not matter Nijantam? if it is Atmanepadi. See, that's why I was asking. So Nijantam will always be in Atmanepadi, right? No. I'm confused. No. I'm really on vacation. Any dhatu, one thing you have to remember, any dhatu can be Paraspatipadi or Atmanipadi. So, Nijanta Prayoge, they get both rupam. Pasmepadi api rupam bhavati, Atmanepadi api bhavati. Yeah. Okay. So that's not Karmani Prayoga. It's not. No. Okay. Okay. Avagatam? Avagatam. It's still confusing, but I have to think about it. Aham chintayami. Chintayishyami.
And then punya kritaha. No, we didn't finish, Mahoday. अस्तु Okay. अवगतं no punya no kritaha क्षम्यताम् bhagyavantah, Mahoday. कुत्र अस्ति किमपि अभवत् वा It's bhagyavantah. It's bhagyavantah. Bhagya. no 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 क्षम्यतां तत्र टङ्कणदोषः अस्ति अस्तु Okay. All right. क्षम्यताम् All right. And then hitam is पथ्यं patyam. समानार्थकः Okay. Jagati loke. अवगतं वा Avagatam. अस्तु इदानीम् आकरणक अन्वयः कथं भवति इति भवती वदति वा एकनिमिषं तत्र स्लैड् शो करोमि प्रथमवाक्यं प्रथमं स्वीकरोति वा अस्तु क्रियापदं किम् अस्ति Prinayet. न क्षम्यतां किमर्थं तत्र भवति ओ अस्तु तत्र यः सः अस्ति चेत् सः पुत्रः भवति कनेक्टिंग टू सेंटेंसेस अस्तु सः पुत्रः इति लघुवाक्यं एकनिमिषः महोदय अस्तु चिन्ता मास्तु वनमाला महोदय भवती रमा महोदय भवती कंटिन्यू करोति वा क्रियापदं भवति कः भवति पुत्रः भवति पुत्रः भवति देन् कः प्रीणयेत् भवती एव करोतु रुक्मिणी महोदय एव तत्र आनयति वा ओके कः भवति क्षम्यतां वनमाला महोदय कः भवति सः पुत्रः भवति सः पुत्रः कः भवति यः प्रीणयेत् यः प्रीणयेत् अस्तु अनन्तरं कं प्रीणयेत् कैः भवति कं प्रीणयेत् पितरं प्रीणयेत् तत्र पितरम् अस्ति वा सुभाषित अस्ति Yeah, I think so. एवं वा अस्तु क्षम्यतां तत्र कापि पेस्ट् वाक्यविश्लेषणं तत्र त्यजतु किमर्थम् इत्युक्ते पूर्वस्मिन् श्लोकस्य तत्र लिखितमस्ति क्षम्यताम् अस्तु तत्र अवगतं वा यः पुत्रः पितरं प्रीणयेत् कैः प्रीणयेत् सुचरितैः तद्गुणैः प्रीणयेत् अस्तु वा सः उत्तमपुत्रः अनन्तरम् अग्रिमवाक्यं कथमस्ति भवती पठतु भवति क्रियापदम् अगेन् भवति किं भवति तद् कलत्रं भवति किं कलत्रं भवति यद् इच्छति किम् इच्छति हितमेव इच्छति कस्य हितं भर्तुः किमर्थं तत्र यद् अस्ति तत्र हितस्य विशेषणं हितम् इस् नपुंसकलिङ्गपदम् अस्तु तस्मात् तत्र यत् हितम् इच्छति हितमेव इच्छति नथिङ्ग् एल्स् इस् नाट् थिङ्किङ्ग् आफ् एनिथिङ्ग् एल्स् एम्फसैसिङ्ग् हितं तत्र अस्तु वा अवगतं वा अग्रिमवाक्यद्वयम् अस्ति तदपि पठतु महोदय तृतीया यः प्रीणयेत् ओके नो तत्र तृतीयवाक्यस्य क्रियापदमस्ति वा प्रथमं तत्र पश्यतु न अस्तु भवति इति स्वीकरोतु भवति अस्तु अनन्तरं किं भवति किं तद् मित्रं अनन्तरं कीदृशं मित्रं समक्रियं मित्रं सम्यक् ओके and then समक्रियं मित्रं भवति
Okay, Anantaram? I'm trying to remember. This is Apadis. What is the question for Kai? किमर्थ सप्तमी विभक्त्याम् अस्ति खलु कदा Keshu. कदा कदा और कस्मिन् Okay, समये kada samakri. Oh, kada, right. Kati samaye. Okay. Kada apadi sukhe cha bhavati. That is done. Chaturtha vakyah. Yad kriyapadam again here is labhante. Ke labhante. Ke labhante. पुण्यकृतः यद् पुण्यकृतः लभन्ते कुत्र लभन्ते जगति किं लभन्ते एतत्र सम्यक् कुत्र किमर्थं तत्र स्थानमस्ति जगति लोके अवगतं वा सम्यक् वा इदानीं कथां ओके या कथां प्रति तत्र गच्छामः चेत् तत्र रियल् अभ्यासः भवति खलु किमस्ति तत्र लघुकथा अस्ति तत्र व्याकरणं सम्यक् अवगमनं भवति संस्कृतभाषायां प्रयोगः कः इति सम्यक् तत्र ज्ञातुं शक्नुमः कथा मार्गेण तत्र रमा महोदय भवती पठति वा सम्यक् लघुकथा एव किञ्चित् वरुणमन्त्रः एकनिमिषम् अष्टादशभ्यः वर्षेभ्यः पूर्वं प्रावृत्ता इयं घटना स्यानन्दपुरे पद्मनाभस्वामिनः देवालयस्य पुरतः पद्मतीर्थं नाम तडागः विद्यते also विद्यते ओके विद्युदातु कदा विद्यते कः अर्थः तडागः इस् देर् अस्ति भवति सम्यक् सम्यक् अस्तु तत्र इयं किमर्थं तत्र इयम् अस्ति इदं शब्दस्य इयं किं लिङ्गं किं नपुंसकलिङ्गम् इयम् इमौ इमे इमम् अयम् इति पुल्लिङ्गे भवति इदम् इति नपुंसकलिङ्गे भवति इयम् इति स्त्रीलिङ्गे भवति किमर्थं तत्र स्त्रीलिङ्गं घटना अस्तु वा इयं घटना ओके विद्यते अग्रे 2003 तमे वर्षे घटना is incident okay so tatra pravritta means it happened abhavat so in this ashtadashya varshe purvam means 18 years ago astu va 18 years ago this incident happened tatra swamin iti shabdasya षष्ठी विभक्ति स्वामिनः षष्ठी विभक्ति पद्मनाभस्वामी इति स्वामिनः देवालयस्य पुरतः पद्मतीर्थम् इति एकः लघु नदी किमपि लघु नदी क्षम्यतां किम् अभवत् अस्तु वा अनन्तरं किम् अग्रे पठतु महोदय 2000 संख्या 2003 तमे वर्षे वा त्रयस्समे वर्षः इत्युक्ते पुल्लिङ्गपदं त्रयः तमे वर्षे त्रयस्तमे वर्षे प्रयतमे कथं भवति नित्य बहुवचनं भवति परन्तु तत्र सहस्रम् इति एकवचनान्तशब्दः खलु अस्तु
You have to see that. Saha tadagah nirjalah. Tadagah nirjalah jatah. Tatra Jalam nasti nirjalah. nirjalah. Katanchit ayam tadagah जलपूर्णः स्यात् इति जनाः अचिन्तयन्. सम्यक्. तत्र कथञ्चित् निश्चितं नास्ति. कथञ्चित् somehow. कथम् इत्युक्ते how, somehow इत्युक्ते कथञ्चित् निश्चितं नास्ति. तत्र इदं शब्दस्य अयम् इति पुल्लिङ्गरूपम् अस्ति. किमर्थं तटाकः इति पुल्लिङ्गरूपं. जलपूर्णः स्यात् विधिलिङ्ग. तत्र विधिः अस्ति. अस्तु वा? प्रायः it might have been जलपूर्णा इति जनाः अचिन्तयन्. बहुवचन लङ्लकाररूपम्. अग्रे तदा डा साम्बशिव नामकः कश्चन सज्जनः तत्र आगतः. एक उत्तमपुरुषः तत्र आगतः. सः जनान् उद्दिश्य अवदत्, मया सह 250 जनाः कार्यं 150 जनाः कार्यं कर्तुं सज्जनाः किम्? सज्जाः किम्? सज्जाः मीन्स् सिद्ध. ओ सज्जाः सिद्धाः. ओके इति. तदा सर्वे उक्तवन्तः, वयं भवता सह कार्यं कर्तुं सज्जाः इति. सो तत्र साम्बशिवः इति एकः अस्ति. सज्जनः तत्र आगत्य सः किम् उक्तवान्? So are you ready to do something? So what he is going to say now? अस्तु वा? मनमल महोदय, भवती अग्रिमपङ्क्तिं पठति वा? साम्बशिवः तिरुवनन्तपुरीये वैद्यकीय महाविद्यालये अध्ययनं कृतवान्. बुद्धिमान् च. So he is कक्षायां सर्वदा अध्ययनम् अवगतं खलु? He studied there and also सम्यक्. अध्ययनं. कक्षायां सर्वदा प्रथमस्थानं तस्य एव. He came first in the नाटी विज्ञानविषये तस्य महत् अध्ययनम् आसीत्. नाटी जोस्य नाट्यविषये तस्य महत् अध्ययनं. न केवलं वैद्यकीयविषये अपि तु वेदोपनिषदिषु अपि तस्य अध्ययनम् आसीत्. Not only medicine and also Vedam. He studied अध्ययनं वेदोपनिषद. सेवानि वृत्त्यनन्तरं सेवान् वृत्त्य अनन्तरं सः वेदाध्ययने निरतः जातः. After doing all the seva services, anantaram he was focusing more on studying Veda. अस्तु. रुक्ममहोदय, भवती समापयति वा? अस्तु महोदय. साम्बशिवः तत्रत्यान् अवदत्, श्वः ब्राह्मे मुहूर्ते उत्थाय स्नानं कृत्वा आर्द्रवस्त्रं धृत्वा अनशनाः सन्तः सर्वे आगच्छेयुः इति. So tomorrow early morning, Brahme Muhurte, early in the morning, the first Brahma Muhurtam, Uttaya, get up, Snanam Kutva, do your Snanam, Ardra Vastram Dhritva. What is Madi Vastram? I don't know what. No, Ardra means half, just a bare body. Not half full, waist. Not fully covered. Okay, okay. Ardra. Okay, Anashanaha
शन इति धातु शन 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 सन्तः, इत्युक्ते भोजनं सर्वे आगच्छेयुः अन मीन्स् without विपरीतार्थः not eating not eating. Okay, अनन्तरं everybody come here. Okay. सन्तः इत्युक्ते अस् धातोः शत्रुप्रत्ययः सत् इति भवति स्वसत् सन्तौ सन्तः बहुवचने अस्ति मीन्स् भवति be there Okay. Ichcheyuः. Okay. So agacheyuः, please come. तदपि विधिलिङ्गकारः एव अग्रिमम् Then तदनन्तरं परेद्येवी has it come? पठति वा महोदय I can't see anymore nowadays. तत्र परेद्येवी उक्ते समये okay, yeah. अपरिमितसङ्ख्याकः परेद्यवि उक्ते समये अपरिमितसङ्ख्याकाः जनाः तत्र सम्मिलिताः अभवन्. So the described time numerous अव्ययपदम् okay, so परद्यवि इत्युक्ते नेक्स्ट् डे इति अर्थः next day Paredyavi. Okay. Ukte samaye, the time he said, aparimita sankhyaakaha janaha, numerous people, tatra sammilitaha bhavan. They all gathered around there. Sarve tadage sthitavantaha. Everybody was standing near that tadagam. Tana uddishya maya kaschana mantraha uchyate. So he tells him, I am going to say some mantraha. Bhavadbihi shraddhaya tasya ucharanam karaniyam. All of you with shraddha, that mantrasya ucharanam, you all should do that. Iti uktva Rigvedasya varuna mantram saha bodhitavan. So the Varuna Mantram that's present in Rigveda, he taught them. He taught all of them. Saha mantraha ekottara shatavaram ucharitaha ekaikena api. Ekottara shatam. Ekottara इत्युक्ते one greater. So 1 greater than 100 is 101. Oh, okay. Ekottara is 1 greater. 1 greater than 100 is 101 times. Okay. That mantram. Avagatam? So tataha tat mantra tataha Samba Shivaha avadat sarve api griham gatva snana bhojanadikam samapya agachatu maya pratiksha karishyate. So now everybody go home and after you take your snanam and bhojanam and etc. come back. I'm going to pratiksha karishyate. That means I'm going to prove it. Iksha means looking, seeing. Pratiksha means expecting. Expecting. Maya pratiksha karishyate. Okay. Tasyam ratrau mahati vrishtihi jata. That night a lot of rain came. Prataha kalabhyantare Padmatirtham jalena purnamasi. So in the next morning, the Padmatirtham was full of water. Varuna mantra shaktihi jananam niswartata niraharadhataya saha Diswartata niraharatadayah chaha vrishti rupam phalam ayachan. So the people's Swartha is selfish, self-centered. Niswartha means without what? I'm sorry. Selfless. Oh, okay. Selfish. Okay. Swartha means you're more selfish about it. But Niswartha means selfless for the common benefit. Yes. Niraharatadayah.
That means what? Niraharata. Without aharam? Vidaharam ityukte without aharam, adaya means of all. Daya everything. Without Vrishti eating, I mean, as like a penance or tapas or whatever. So that vrishti roopam in the form of a rain, phalam, they got that phalam. Aham bhavam tyaktva janehi loka kalyanartham kritasya karyasya phalam idam. Without aham bhavam, giving up aham bhavam, people's loka kalyanartham, for the benefit of everyone, kritasya karyasya, the action done for the loka kalyanam, this is the phalam for that. तावदेव सम्यक् अस्ति वा? इदानीं व्याकरणविषये किञ्चित् तत्र परिशीलयामः इति चिन्तितवती, परन्तु समयः अभवत्। गृहे अपि तत्र अन्वेषणं कर्तुं शक्नोति, अस्तु वा? सम्यक् वा? कर्मणि प्रयोगः कुत्र अस्ति? किमर्थं तत्र कर्मणि प्रयोगः? तत् प्रत्ययः किमर्थम् अस्ति तत्र? किञ्चित् अन्वेषणं करोतु। तत्र कुत्रापि अहं कर्तरि किमर्थम् अस्ति इति अहं तत्र किमपि तत्र अस्ति। ऐ वाण्टेड् टु आस्क् यू बट् तडागः विद्यते तत्र कीदृशं प्रयोगः तत्र विद्यते अस्ति, परन्तु कर्तरि एव तत्र विद्युधातुः विद्यते, तत्र यकारः किमर्थं तुदा गणः अस्ति चेत् चतुर्थगणः अस्ति। अनन्तरं कुत्रापि तत्र निरत कुत्रापि अहं वक्तुम् इष्टवती, कुत्रापि तत्र कर्तरिक्ता ट्रिकी, देर् वास् वन् ट्रिकी कर्तरिक्ता अस्ति। किमर्थं कर्तरिक्ता अस्ति इति तत्र निश्चल तत्र चलनम् अस्ति वा? कुत्रापि जलपूर्णः तत्र निर्जलः तत्र न तत्र नास्ति किमपि तत्र अहं वक्तुम् इष्टवती, इदानीं तत्र सम्यक् न अवगमनं नास्ति। तो गमनक्रिया अस्ति चेत् तत्र कर्तरि प्रयोगः भवति, कर्तरि तत् भवति खलु, तद् चिन्तयतु। यत्र कुत्र कः प्रयोगः अस्ति, अर्थः कः इति किञ्चित् अन्वेषणं करोति वा? भवता सह तत्र कीदृश प्रयोगः? कार्यं कर्तुं सज्जाः इति कुर्मः, वयं कुर्मः। तत्र कर्तरि एव, परन्तु भवता इस तृतीया। किमर्थं तृतीया? सः अस्ति। अनन्तरं मया सह तत्र कर्मणि अस्ति, अस्तु वा? अवगतं भवति। अस्तु। किमपि तत्रत्यान् इत्युक्ते तत्रे ये बहवः सन्ति, तत्र तत्रे स्थिताः के, तत्र तद्धितान्तः अस्ति किञ्चित् भिन्न। तत्रत्याः इत्युक्ते तत्र के जनाः सन्ति ते इति अर्थः। तत्रत्यः, अस्तु वा? तत्रत्यः इत्युक्ते तत्रत्यः द्वितीया विभक्ति शब्दः। नो तत्रत्यः इति अकारान्तपदमस्ति, क्षम्यता अकारान्तशब्दः। तत्र तत्रत्यान् इति द्वितीया विभक्त्याम् अस्ति, व्यक्ति बहुवचनं। सो तत्रत्य इति शब्दस्य कः अर्थः? तत्र के जनाः सन्ति ते। ओ तत्र के, ओके। अनन्तरं किम् अस्ति? किमपि ट्रिकी वन् वास् देर्, सो ऐ वाण्टेड् यू टु थिङ्क् अबौट् इट् अण्ड् देन् तत्र अन्वेषणं करोतु। तत्र देवालयस्य पुरतः किमर्थं षष्ठी अस्ति? पुरतः अस्ति चेत् उपपदं तत्र षष्ठी विभक्ति भवति। जलपूर्णः प्रथमायाम् अस्ति, किमर्थं? स्यात्। अस्ति इति शब्दस्य विधिलिङ्ग अस्ति इति, क्षम्यताम्, अस्ति इति क्रियापदस्य विधिलिङ्गकारः स्यात् इति भवति, अस्तु वा? अनन्तरम् उद्दिश्य बहवः तत्र उद्दिश्य इति भवति, इत्युक्ते जनान् प्रति वदति, जनान् उद्दिश्य वदति इति अर्थः, अस्तु वा? अनन्तरं किम् अस्ति?
तत्र किमर्थं तत्र सप्तमीः अस्ति? निषादि वेद उपनिषदः वेद उपनिषदः उपनिषादि दिटि and etc इति अर्थः and etc and all of them आदिषु आदि यत्र कुत्र आदि भवति रामादयः the group it considered as group अस्तु वा तस्य अध्ययनम् आसीत् किमर्थं तत्र सप्तमी भवति तत्र in which in Vedadhyanam also तत्र किमपि कुत्रापि कर्तरि अहं तत्र कुत्र अस्ति इति इदानीं सम्मिलिताः मिल्ल धातुः कर्मक धातुः तत्र प्रथम सह रामं मिलति अशुद्धं वाक्यं रामेण सह मिलति रामं न मिलति भवति अस्तु वा रामेण सह मिलति मिल् धातुः सः कर्मक धातुः अस्तु वा अनन्तरं किमस्ति उच्यते अपि तत्र वच् धातोः कर्मणि प्रयोगः अस्तु वा करणीयं तप् प्रत्यय अनीय प्रत्यय अपि विधिलिङ्गकारः यत्र कुत्र विधिः अस्ति यू केन् रिप्लेस् इट् वित् नाम तप् प्रत्यय क्षम्यतां तव्य अस्तु वा सो लघुवाक्यं किं भवद्भिः करणीयं किमर्थं तत्र करणीयं नपुंसकलिङ्गे अस्ति उच्चारणम् अस्तु वा so it's not ucharanam is not in ditiya it's only prathama because in karmani prayoge karma padam prathama eva bhavati astu va so it karma padam anusarati so karaniyam tatra kim ucharanam nasti chet kimapi श्रद्धा अस्ति इति चिन्तयतु श्रद्धा करणीया भवति श्रद्धा करणीया उच्चारणं करणीयम् इट् विल् जस्ट् फॉलो वाट् एवर् द श्रीलिङ्ग पदम् अस्ति तत्र प्रतीक्षा करणीया तत्र प्रतीक्षा अस्ति खलु प्रतीक्षा करणीया नाट् करणीया अस्तु अवगतं वा अवगतं इदानीं समयः जातः क्षम्यतां विलम्बः जातः समापयामः कृपया आगच्छतु प्रसन्ना इदानीम् आगन्तुं शक्नोति भारतदेशे अस्ति सा अस्तु वा इदानीं किमपि क्लेशः अस्ति इति चिन्तयामि प्रायः अग्रिममासे आगन्तुं शक्नोति उमा महोदय परीक्षां करोति इदानीं न जानामि सा उक्तवती सो जनद्वयस्य क्लेशः अस्ति कृपया वर्गे आगच्छन्तु अस्तु वा सम्यक् लाभाय भवति धन्यवादः रघु महोदय भारतदेशे अस्ति इदानीं परन्तु इदानीम् आगतवती धन्यवादः वेकेशन् यु आर् आन् वेकेशन् रैट् महोदय अस्तु न श्रूयते अस्तु महोदय next week I don't think I will be able to oh yeah my daughter has come so I'm a little busy yeah December masa is very tricky yeah my yes come from California try your best that's all I can say Mahodaya so I don't want to yeah I know next week I'm going to Chennai so I will not be able to yeah Mahodaya I have to last week with all the rain and power cut I am in Chennai and so we had with the power cut and rain and stuff we had so many problems so yeah I heard Mahodaya it was very lot of problem right in Chennai yeah. So many people have suffered. Dhanyawad Mahodaya out of all the challenges you came from Chennai you are attending you are on vacation right astu Mahodaya okay astu धन्यवाद I can't remember half the things न स्मरामि चिन्ता मास्तु महोदय इदानीम् अग्रिमकक्षायां किञ्चित् अधिक अभ्यासं कुर्मः अस्तु वा महोदय समापयति वा सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः श्रीगुरुभ्यो नमः हरिः ओम् धन्यवादः धन्यवादः महोदय